पेज नंबर 111 सः पठतु सा लिखतु तौ चर्चतां त्वं मिल आवां वदाव यूयं गायत ते सूचयन्तु युवां सिञ्चतं गायकौ गायतां बालिके गणयतां छात्राः स्मरन्तु वैद्यः यच्छतु गायकाः गायन्तु देवः पालयतु वयं त्यजाम भवान् नमतु भवती जानातु वाहनानि गच्छन्तु माता पचतु एषा हसतु एताः क्रीडन्तु भवत्यः नृत्यन्तु अर्चकः अर्चतु अहं दण्डयामि युवां पिबतं ते बालिके क्रीडताम्. ओम तत्सत्.